नमस्कार मित्राणि शुभसन्ध्या। अद्य सायंकाले वयं मानसिकयोग्यता अधिकार इत्युक्ते रीजनिङ्ग् विषये चर्चां कृतवन्तः। संस्कृतभाषया एव सम्पूर्णं सत्रमेव आसीत्। भवन्तः यदि तत् सत्रम् एतावत्पर्यन्तं न दृष्टवन्तः उपरि ऐ बटन् मध्ये लिङ्क् अस्ति, गत्वा द्रष्टुम् अर्हन्ति। सम्प्रति वयं चर्चां कुर्मः संस्कृतव्याकरणसम्पर्के एव। व्याकरणस्य एकं प्राक्टिस् सेट् एव अभ्यासं कुर्मः, यत्र 30 प्रश्नाः सन्ति। तेषां समीचीनम् उत्तरमपि किं भवति तदपि जानीमः। सत्रमिदं सर्वेषां कृते एव लाभदायकम् अस्ति। यदि भवन्तः DAV परीक्षार्थं यदि सिद्धतां कुर्वन्ति अथवा शिक्षाशास्त्रे प्रवेशपरीक्षार्थमपि यदि सिद्धतां कुर्वन्ति, सर्वेषां कृते एव सत्रमिदम् अत्यन्तं महत्त्वपूर्णम् अस्ति। अतः भवन्तः अवश्यं पश्यन्तु, अन्तिमं पर्यन्तं पश्यन्तु। प्रत्येकस्य प्रश्नस्य अपि समुचित उत्तरमपि किं भवति तदपि भवन्तः अवश्यमेव अधोभागे कमेण्ट् बाक्स् मध्ये एव अवश्यं नाम सूचयन्तु एव। तर्हि प्रारम्भं कुर्मः एव। अद्य अस्माकं चर्चासत्रे ये विषयाः सन्ति, यथा स्त्रीप्रत्ययात् प्रश्नाः सन्ति, प्रकृतिप्रत्ययतः प्रश्नाः सन्ति, कारकसन्दर्भात् अपि प्रश्नाः सन्ति, पुनश्च णत्वविधि सत्त्वविधि सन्दर्भात् अपि प्रश्नाः वर्तन्ते एव। विशेष्य विशेषणतः अपि प्रश्नाः सन्ति, शब्दरूपात् अपि शब्दाः सन्ति। अत्रापि विस्मृतवान् एव, धातुरूपतः अपि प्रश्नाः सन्ति, परिभाषाप्रकरणतः अपि प्रश्नाः सन्ति। वदामः चेत् आहत्य सर्वेषु विषयेषु प्रश्नाः सन्ति एव। नाम ये केऽपि व्याकरणविषयाः सन्ति, ये विषयेषु अपि प्रतियोगितापरीक्षासु प्रश्नाः आगच्छन्ति, तेषु सर्वेषु भागेषु अत्र प्रश्नाः उल्लिखिताः सन्ति एव। अत्र पश्यन्तु, प्रथमं प्रश्नं किमस्ति एकवारं। प्रारम्भिकसमये प्रत्ययसन्दर्भात् एव प्रश्नः अस्ति। धृत्वा, क्षम्यतां, घृत्वा। घृत्वा इत्यत्र कः प्रत्ययः अस्ति इत्युक्ते अत्र प्रकृतिप्रत्ययसन्दर्भात् एव प्रश्नः अस्ति। घृत्वा इत्यत्र कः प्रत्ययः भवति? ता प्रत्ययः, शानच् प्रत्ययः, तवतु प्रत्ययः, त्वा प्रत्ययः। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति त्वा प्रत्यय इति। घृत्वा मध्ये प्रत्ययः अस्ति, त्वा प्रत्ययः। कदाचित् ध्रुस्थाने घ इति अभवत्, धृत्वा इति भवति। धृत्वा धारणं कृत्वा धृत्वा इति भवति। त्वा प्रत्ययस्य प्रयोगः कथं भवति? यथा पठ् धातु अस्ति, पठ् धातु अनन्तरं त्वा प्रत्ययस्य योजनं भवति चेत् तद्भवति पठित्वा। तथैव गमयुक्तत्वा गत्वा, लिखयुक्तत्वा लिखित्वा, चलयुक्तत्वा चलित्वा, बदयुक्तत्वा उक्त्वा। अत्र किञ्चित् ध्यानं दातव्यं। यथा चलित्वा पठित्वा लिखित्वा भवति तथैव न भवति। वदयुक्तत्वा उक्त्वा एवं भवति एव। सामान्यं परिवर्तनम् अस्ति एव, एतत् स्मरणे स्थापयन्तु एव। अवगतवन्तः? सम्यक् उत्तरं किं भवति? धृत्वा इत्यत्र कः प्रत्ययः भवति? तवत्वा प्रत्ययः भवति। तथैव अन्येषां सानच् प्रत्ययस्य अत्र प्रयोगः न भवति। अतः यदि पश्यामः चेत् तवतु प्रत्ययस्य प्रयोगः भवति चेत् किम् उत्तरं शुद्धं भवति? यदि तवतु प्रत्ययस्य प्रयोगं भवति धृत्वा चेत् तत्र धारितवान् इति शुद्धं भवति, अथवा धारितवती इति शुद्धं भवति। तथैव ता इति प्रत्ययस्य यदि प्रयोगं भवति धृतः इति प्रत्ययः भवति एव। अतः सम्यक् उत्तरमपि ज्ञातव्यं, विकल्पे अपि किं भवति तदपि ज्ञातव्यम् अस्ति एव। अग्रे पश्यन्तु, परवर्ती प्रश्नः अस्ति। पुनश्च प्रकृतिप्रत्ययसन्दर्भात् एव अस्ति। शयनम् एकं पदम् अत्र उल्लिखितम् अस्ति, शयनम् इति। शयनं पदे प्रकृति किं, प्रत्ययः किम्? एतत् प्रकृति किम् अस्ति, अत्र प्रत्ययः किं भवति, एतदेव वक्तव्यम् अस्ति। सैयुक्त अच्, सीयुक्त णिनि, सोयुक्त इन्, सिङ्युक्त ल्यूट्। पश्यन्तु, अत्र अत्यन्तः सरलः प्रश्नः अस्ति एव। प्रश्नः अस्ति शयनम् इति। शयनं पदे किं प्रकृतिः अस्ति, किं प्रत्ययः अस्ति? पश्यन्ति चेत् अत्र शयनं मध्ये मूलधातुः किम् अस्ति? सिङ् धातुः अस्ति। एतेषु चतुर्षु विकल्पेषु भवन्तः कुत्रापि सिङ् इति धातुं द्रष्टुं न पारयन्ति। पश्यन्ति चेत् केवलं चतुर्थविकल्पे एव एतत् सिङ् इति उल्लिखितः अस्ति। अतः सम्यक् उत्तरम् अत्र एव सिङ् इति दृष्ट्वा एव ज्ञातुं पारयामः। अत्र समीचीनम् उत्तरं किं भवति? चतुर्थविकल्पः इति। तथापि प्रत्ययः किम् अस्ति? ल्यूट् प्रत्ययः अस्ति। ल्यूट् प्रत्ययस्य अन्ते किम् आगच्छति? अन् इति आगच्छति। क्षम्यताम्, अत्र लेखने कदाचित् समस्या भवति एव। अत्र प्रत्ययः किम् आगच्छति? अन् इति प्रत्ययः आगच्छति। क्षम्यतां, ल्यूट् इति प्रत्ययस्य अन्ते आगच्छति अन् इति। केचन शब्दानाम् उदाहरणानि इदानीं स्थापयामि भवतां पुरस्तात्। यथा पठ् इति अस्ति, पठ् अनन्तरं ल्यूट् आगच्छति चेत् पठनम् इति भवति। अत्रापि पठ अनन्तरं कस्य आगमनम् अभवत्? अन इत्यस्य ल्यूट् स्थाने। तथैव गमयुक्त ल्यूट् गमनं, तथैव चलयुक्त ल्यूट् चलनं, गमयुक्त ल्यूट् गमनं। क्षम्यताम्, अत्र लेखने काचित् समस्या भवति एव। गमनं, चलयुक्त ल्यूट् चलनं, एवं प्रकारेण मध्ये मध्ये परिवर्तनं भवति एव। शयनम् अत्र भवति सिङ्युक्त ल्यूट् शयनम् इति।
अग्रे पश्यामः परवर्ती प्रश्नं प्रति गच्छामः तृतीय प्रश्नं प्रति शिष्यः इत्यस्मिन् पदे कः प्रत्ययः अस्ति शिष्यः इत्यस्मिन् पदे कः प्रत्ययः भवति यत् प्रत्ययः ल्यप् प्रत्ययः अण्यत् प्रत्ययः क्यप् प्रत्ययः समीचीनम् उत्तरं किं भवति भवन्तः वक्तुम् अर्हन्ति एव शिष्यः इत्यस्मिन् पदे कः प्रत्ययः भवति यत् प्रत्ययः ल्यप् प्रत्ययः अण्यत् प्रत्ययः क्यप् प्रत्ययः पश्यामः चेत् अत्र समुचितम् उत्तरं भवति एव क्यप् प्रत्ययः इति शिष्यः इत्यस्मिन् पदे कः प्रत्ययः भवति वा अथवा भवितुम् अर्हति क्यप् प्रत्ययः भवितुम् अर्हति एव तथैव ल्यप् प्रत्ययस्य उदाहरणं पश्यामः चेत् ल्यप् प्रत्ययः किं भवति धातु अनन्तरं ल्यप् प्रत्ययस्य आगमनं भवति तत्रापि उपसर्गस्यपि आगमनं भवेत् एव यथा बि जुक्त ज्ञा जुक्त ल्यप् अत्र किं भवितुम् अर्हति विज्ञाय अथवा विज्ञाप्य इति भवितुम् अर्हति एव अस्तु अत्र सम्यक् उत्तरं शिष्यः इत्यत्र इत्यस्मिन् पदे शुद्धं प्रत्ययं किं भवति क्यप् इति पदमेव शुद्धम् अत्र भवति एव परवर्ती प्रश्नं प्रति गच्छामः परवर्ती प्रश्नः अस्ति नम जुक्त तुमुन् पुनश्च प्रत्ययसन्दर्भात् प्रश्नः अस्ति एव नम जुक्त तुमुन् प्रत्यययुक्तं पदं किं नम जुक्त तुमुन् मध्ये प्रत्यययुक्तं पदं किं भवति नमितुम् अथवा नमित्वा नन्तुं नमनीय समीचीनम् उत्तरम् अत्रापि किं भवति भवन्तः कामेण्ट् बाक्स् मध्ये अवश्यं वदन्तु पश्यामः चेत् तत्र सम्यक् उत्तरं भवति नम जुक्त तुमुन् नन्तुम् इति रूपं शुद्धं भवति कथम् एतद् अवगच्छन्तु एव नम धातु अस्ति नम धातु नमस्कारक्षेत्रे नमामि सः नमस्कारं कर्तुम् इच्छति नन्तुम् इच्छति एवं तस्य पदं भवति नमितुं तु न भवितुम् अर्हति अतः त्रुमुन् प्रत्ययस्य प्रयोगः भवति अतः नमितुं न शुद्धं भवति नमित्वा त्वा प्रत्ययस्य प्रयोगः भवति चेत् नमित्वा इति पदं शुद्धं भवति नम जुक्तत्वा नमित्वा नमित्वापि न भवति तत्र तदपि अशुद्धं भवति एव कदाचित् किन्तु अत्र शुद्धम् अस्ति नन्तुम् इति तुमुन् प्रत्ययस्य योगे नन्तुम् इति पदमेव शुद्धं भवति नत्वा इति भवति त्वा प्रत्ययस्य प्रयोगः भवति चेत् नत्वा इति भवति नमनीय एतदपि अशुद्धं भवति एव सम्यक् उत्तरम् अत्र भवति नन्तुम् इति अस्तु परवर्ती प्रश्नं प्रति गच्छामः विज्ञाय पदे प्रत्ययः अस्ति विज्ञाय पदे कः प्रत्ययः अस्ति इति प्रश्नं करोति णिच् प्रत्ययः ल्यप् प्रत्ययः अण्यत् प्रत्ययः यत् प्रत्ययः पश्यामः चेत् अत्र शुद्धम् उत्तरं भवति भवन्तः वदन्तु अत्र कामेण्ट् बाक्स् मध्ये किं शुद्धम् उत्तरं भवितुम् अर्हति विज्ञाय पदे शुद्धं प्रत्ययः भवति ल्यप् प्रत्ययः इति पश्यन्तु ल्यप् प्रत्ययस्य यदा व्यवहारः भवति तदा किं भवेत् सर्वदा अन्तिमे समये क्षम्यताम् अन्तिमे यः भवेत् पुनश्च प्रारम्भिकसमये उपसर्गः भवेत् मध्ये कः भवेत् नाम धातु भवेत् एव किन्तु प्रारम्भिकसमये उपसर्गः अन्तिमे य भवेत् एव ल्यप् प्रत्ययस्य यथा चिह्नम् अस्ति य इति आगच्छति यथा अन्येषामेव त्वा प्रत्ययस्य त्वा इति आगच्छति तथैव ल्यप् प्रत्ययस्य य इति तस्य वर्णः भवति एव अतः अत्र ध्यानं दातव्यं य इति अन्ते भवेत् उपसर्ग प्रारम्भिकसमये भवेत् एव इदानीम् एतस्य उत्तरं भवन्तः ज्ञातुम् अर्हन्ति समाधानं कर्तुम् अर्हन्ति विज्ञाय बीजुक्त ज्ञाजुक्त ल्यप् विज्ञाय इति रूपं शुद्धं भवति एव तथैव इतोपि सामान्यतया उदाहरणानि स्थापयामि यथा आगम्य अत्र एकं पदमस्ति लिखामि एव एकवारं भवन्तः एतस्य समाधानं कुर्वन्तु आगम्य आगम्य अत्र कः प्रत्ययः किं धातु अस्ति किम् उपसर्गः अस्ति भवन्तः वदन्तु अनन्तरम् अग्रे गच्छामः पश्यामः चेत् तत्र उपसर्गः अस्ति आङ् उपसर्गः पुनश्च गम् धातु अनन्तरं ल्यप् प्रत्ययः क्षम्यतां लेखने कदाचित् समस्या अत्र भवति एव अनन्तरम् अस्ति ल्यप् प्रत्ययः इति तथैव अन्यमेकम् उदाहरणं स्थापयामि आगम्य कथं भवति ज्ञातवन्तः आङ् जुक्त गम् जुक्त ल्यप् आगम्य इति रूपं शुद्धं भवति तथैव प्रचल्य अन्यमेकम् उदाहरणम् अस्ति प्रचल्य अत्र समाधानं कुर्मः चेत् प्र उपसर्ग चल धातु अनन्तरं ल्यप् प्रत्ययः एतत् सर्वदा स्मरणे स्थापनीयम् एव कथं भवति अन्ते ल्यप् इत्युक्ते अन्ते य आगमिष्यति प्रारम्भिकसमये उपसर्गः आगमिष्यति मध्ये धातु भवति एव अस्तु अत्र शुद्धम् उत्तरं तथैव अस्ति विज्ञाय मध्ये ल्यप् प्रत्ययस्य एव आगमनं भवति एव परवर्ती प्रश्नं प्रति गच्छामः ह्रस्वस्वरस्य उच्चारणकालः कः सम्प्रति परिभाषाप्रकरणात् एव प्रश्नः अस्ति ह्रस्वस्वरस्य उच्चारणकालः कः एकमात्रकालः द्विमात्रकालः त्रिमात्रकालः चतुर्मित्रकालः पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति ह्रस्वस्वरस्य उच्चारणकालः भवति एकमात्रकालः ह्रस्वस्वरं यदा वयम् उच्चारणं कुर्मः यथा ह्रस्वस्वर अ इति अस्ति ह्रस्वस्वरः के अपि ज्ञातव्यमेव अ
पुनश्च इ उ अनन्तरं रु एते चत्वारः हर्षस्वराः सन्ति। एतेषाम् उच्चारणकालः किम् अस्ति सर्वदा एकमात्रकालः एव भवति एव। एतेषां चतुर्णाम् उच्चारणकालः अस्ति किं नाम एकमात्रकालस्य एव आवश्यकता भवति एव। हर्षस्वरस्य उच्चारणकालः एकमात्रकालः एव। अस्तु अग्रे गच्छामः। अनन्तरम् एतेषां योजनेन एव पुनश्च एतयोः वर्णयोः योजनेन एव आ इति वर्णस्य नाम उच्चारणं भवति। तस्य वर्णस्य उच्चारणकालः नाम दीर्घः भवति एव। इत्युक्ते हर्षस्वरस्य उच्चारणकालः एकमात्रकालः, दीर्घस्वरस्य उच्चारणकालः द्विमात्रकालः, प्लुतस्वरस्य उच्चारणकालः त्रिमात्रकालः। एवं कदाचित् अपि वाक्यमपि अस्ति एव। अतः पश्यामः चेत् समीचीनम् उत्तरं भवति अत्र एकमात्रकालः हर्षस्वरस्य भवति इति। परवर्ती प्रश्नं प्रति गच्छामः। चतुर्नपुंसकलिङ्गे प्रथमायां चतुर्शब्दः अस्ति किल संख्यावाचकचतुर्शब्दः, तस्य नपुंसकलिङ्गे प्रथमविभक्त्यां किं भवति इति प्रश्नं करोति। चत्वारि चत्वारि चत्वारः चतस्रः चतुर्णां। समीचीनं विकल्पः अत्र किं भवति भवन्तः अपि अत्र वक्तुम् अर्हन्ति एव। चतुर्शब्दस्य नपुंसकलिङ्गे प्रथमविभक्त्यां किं भवति इति पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति चत्वारि इति। अत्र सम्यक् विकल्पः अस्ति चत्वारि इति। एकवारं श्रावयामि। पुल्लिङ्गे किं भवति चत्वारः भवति, स्त्रीलिङ्गे चतस्रः भवति। क्षम्यताम् अत्र सामान्य अत्र अद्य तथा लेखने तथा व्यवस्था नास्ति, अतः समस्या मध्ये मध्ये भवति। चतस्र इति कुत्र भवति स्त्रीलिङ्गे भवति, नपुंसकलिङ्गे किं भवति चत्वारि इति भवति एव। अतः सम्यक् उत्तरम् अत्र भवति चत्वारि इति। चतुर्णां तु तस्य षष्ठीविभक्तिः एव अस्ति एव, परित्यजन्तु एव। अत्र केवलं सामान्यरूपेण पश्यामः चेत् पुल्लिङ्गे चत्वारः इति शुद्धं भवति, स्त्रीलिङ्गे चतस्रः इति भवति, चत्वारि इति नपुंसकलिङ्गे भवति। अतः चतुर्शब्दस्य नपुंसकलिङ्गे प्रथमविभक्त्यां किं सम्यक् अस्ति चत्वारि इति रूपमेव अत्र समीचीनं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। अल्प अक्षरं किम् अस्ति? परिभाषाप्रकरणात् एव प्रश्नः अस्ति। अल्प अक्षरं किम् अस्ति? सूत्रं, चत्वारि विकल्पाः सन्ति एव, सूत्रं, भाष्यं, विवरणं, वृत्तिः। पश्यामः चेत् तत्र सम्यक् उत्तरं भवति अल्प अक्षरं सूत्रम्। अल्प अक्षरमध्ये वयं कस्य नाम कं सामान्यरूपेण नाम सामान्यरूपेण स्थापयितुं शक्नुमः सर्वेषां पुरतः सूत्रमेव। अल्प अक्षरं सूत्रं भवति। यथा इको यणाचि एकं सूत्रम् अहम् अत्र स्थापयामि भवतां पुरस्तात् एव। किमस्ति इको यणाचि? लेखनतः कदाचित् समस्या भवति एव। किमस्ति इको यणाचि? इको यणाचि, इको यणाचि इति सूत्रम् अस्ति एव किल। अत्र सम्पूर्ण इको यणाचि सूत्रे व्याख्यानम् अस्ति एव, किन्तु इको यणाचि इत्यस्य अत्र अर्थं किम् अस्ति? इक् प्रत्ययस्थाने यण् प्रत्ययस्य आदेशः भवति। एतादृशं बृहत् वाक्यम् अत्र लघुरूपेण इको यणाचि सूत्रे वदति। अतः एतदेव किं भवति इको यणाचि इति। तथा वृद्धिरादेच्, अत्र वृद्धिरादेच् मध्ये किं भवति नाम हर्षवर्णानां दीर्घ भवति, वृद्धि भवति इति वदति एव। यथा अ इ उ रु एतेषां वृद्धिः भवति इति वदति एव। क्षम्यताम् अहं तु एतद् सन्धिं प्रति एव गतवान्, परित्यजन्तु एतदपि। अस्तु तथापि अत्र समीचीनम् उत्तरं किम् अस्ति? अल्पाक्षरं किम् अस्ति? सूत्रं भवति। अल्पाक्षरं युक्तं सूत्रमेव। परवर्ती प्रश्नं प्रति गच्छामः। क वर्णस्य उच्चारणस्थानः कः? प्रश्नः अत्र भवति क वर्णस्य उच्चारणस्थानः कः अस्ति? स्पष्टः, ईषस्पष्टः, विवृतः, संवृतः। नवमः प्रश्नः अस्ति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। क वर्णस्य उच्चारणस्थानः अथवा उच्चारणप्रयत्नः कः अस्ति? स्थानः तु नास्ति, प्रयत्नः। कस्य उच्चारणप्रयत्नः कः अस्ति? पश्यामः चेत् प्रयत्नः अपि कतिविधः इति अपि कदाचित् प्रश्नः अपि भवितुम् अर्हति। अतः एतदपि कदाचित् स्मरणे स्थापनीयं। प्रयत्नसन्दर्भात् प्रयत्न इत्युक्ते उच्चारणस्थानं तु न भवति एव। प्रयत्न इत्युक्ते कथनस्य शैली इति वक्तुं शक्नुमः एव। प्रयत्न द्विविधं भवति, तदपि ज्ञातव्यम् अस्ति एव, यतोहि अत्यन्तं महत्त्वपूर्णं भवति एव। वर्णप्रकरण पुनश्च परिभाषाप्रकरणे ते सर्वे एव भवन्ति एव। उच्चारणप्रयत्नानां विषये ज्ञातव्यमेव। प्रयत्नः द्विविधं भवति। एकं भवति आभ्यन्तरप्रयत्नः, अन्यम् एकम् अस्ति बाह्यप्रयत्नः एव। आभ्यन्तरप्रयत्नः अपि विभागं भवति। आभ्यन्तरप्रयत्नः चतुर्षु भागेषु विभक्तः भवति। एकं किमस्ति? प्रारम्भिकसमये आगच्छति स्पष्टः, ईषत्स्पष्टः, पुनश्च ईषत् विवृतः, विवृतः संवृतः। क्षम्यताम्, आभ्यन्तरप्रयत्नः पञ्चभागेषु विभक्ताः भवन्ति। ते च वर्तन्ते स्पष्टः, ईषत्स्पष्टः, विवृतः, संवृतः, पुनश्च ईषत् विवृतः। एवं प्रकारेण पञ्चषु भागेषु ते विभक्ताः सन्ति। तद्वदेव बाह्यप्रयत्नाः अपि भिन्नभिन्नरूपेण सन्ति एव। यथा
बिबार श्वासः अघोषः संवारः नाद घोषः अल्पप्राणः महाप्राण एवं प्रकारेण अपि अभ्यन्तरप्रयत्नः अपि नवभागेषु विभक्ताः सन्ति अष्टभागेषु विभक्ताः सन्ति एव क्षम्यताम् अष्टभागेषु विभक्ताः सन्ति इत्युक्ते प्रयत्नः कतिविधः तु द्विविधः भवति एकम् अस्ति आभ्यन्तरप्रयत्नः अन्यम् एकम् अस्ति बाह्यप्रयत्नः इति क इति वर्णस्य प्रयत्न उच्चारणप्रयत्नः कः अस्ति इत्युक्ते स्पष्टः भवति एव परवर्ती प्रश्नं प्रति गच्छामः अधोलिखितेषु कुत्र स्वाभाविकं सत्वं भवति अधो यत्र लिखितम् अस्ति तेषु केषु कुत्र स्वाभाविकरूपेण सत्वविधिः भवति इति प्रश्नं करोति एव पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति भाषते इति अत्र शुद्धम् उत्तरं भवति एव परवर्ती प्रश्नः अस्ति व्याकरणसन्दर्भीय एव छद्मव्याकरणं भवति यत् छद्मव्याकरणम् अस्ति तद् व्याकरणं किं भवति प्रक्रियाव्याकरणं सूत्रात्मकव्याकरणं व्याख्यात्मकव्याकरणं व्यावहारिकं व्याकरणं पश्यामः चेत् समीचीनम् अत्र उत्तरं भवति व्याकरणं व्यावहारिकं व्याकरणं भवति छद्मव्याकरणं व्यावहारिकव्याकरणं भवति इत्युक्ते व्याकरणस्य काचित् परम्परा अस्ति एव ऐन्द्रव्याकरण चान्द्रव्याकरण एवं प्रकारेण किं भवति एतस्य व्याकरणस्य परम्परा अस्ति एव तत्र व्याकरणपरम्परा मध्ये वयं पश्यामः चेत् तत्र सम्यक् भवति एव नाम व्यावहारिकरूपेण यस्य व्याकरणस्य साम्प्रतिकसमये व्यवहारं भवति तद्भवति एव व्यावहारिकव्याकरणं छद्मव्याकरणम् इति भवति एव परवर्ती समये अग्रे पश्यामः अग्रिमं प्रश्नं प्रति गच्छामः उच्चारितवाणी का अस्ति उच्चारणसन्दर्भात् एव प्रश्नः आगच्छति उच्चारितवाणी का भवति परा पश्यन्ति मध्यमा वैखरी पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति उच्चारितवाणी अथवा मुखनिःसृतवाणी भवति वैखरी एव उच्चारित अथवा मुखनिःसृतवाणी भवति वैखरी परवर्ती प्रश्नं प्रति गच्छामः 13 प्रश्नः अस्ति यत् स्त्रीलिङ्गे षष्ठी बहुवचने किं भवति यत् शब्दस्य षष्ठी विभक्ति बहुवचने तत्र पुनश्च स्त्रीलिङ्गे किं रूपं शुद्धं भवति इति प्रश्नं करोति एव यया याभ्यां यासां यस्यां सम्यक् उत्तरम् अत्र किं भवितुम् अर्हति भवन्तः अपि वक्तुम् अर्हन्ति एव एकमेकं विकल्पमेव एकवारं पश्यन्ति चेत् तत्रापि समाधानं भवन्तः शीघ्रातिशीघ्रं कर्तुं शक्नुवन्ति एव यया इति कुत्र आगच्छति तृतीयविभक्तिमध्ये भवितुम् अर्हति यथा यत् शब्दस्य स्त्रीलिङ्गे कथं चलिष्यति या पुनश्च ये याः या ये यां ये याः अनन्तरं यया यया कुत्र आगच्छति तृतीय एकवचने आगच्छति अतः अयं विकल्पः न भवितुम् अर्हति याभ्याम् इति अस्ति यथा बालकाभ्यम् अतः सिताभ्यं तथैव याभ्याम् अस्ति तृतीय चतुर्थी पञ्चमी मध्ये भवितुम् अर्हति षष्ठीं प्रति आगन्तुमेव न शक्नोति अनन्तरम् अस्ति यासां यस्यां यस्यामपि भवितुं न अर्हति यतो यस्यां किम् अस्ति अत्र सप्तमी विभक्ति एकवचने आगच्छति यस्याम् इति यथा लतायां तथैव भवितुम् अर्हति अतः सम्यक् विकल्पः अत्र यासाम् इति अत्र समीचीनः विकल्पः भवति एव यासाम् इति अत्र तथैव सम्यक् विकल्पः भवति यासाम् इति भवन्तः अपि अत्र अधोभागे सम्यक् उत्तराणि अपि वदन्तु एव किं भवति अन्ते अपि वदन्तु भवन्तः 30 कियत् अङ्कान् आनीतवन्तः अपि परिहियुक्तकारः शुद्धनिष्पन्नरूपं लिखतु सन्धिसन्दर्भात् प्रश्नः अस्ति एव पुनश्च सन्धिसन्दर्भीय प्रश्नः भवति परिहियुक्तकारः अत्र शुद्धं रूपं किं भवति परिष्कारः परिकारः परिष्कारः परिष्कारः अत्र षत्वविधिसन्दर्भात् प्रश्नः अस्ति अवगच्छन्तु एव सन्धिसन्दर्भात् नास्ति षत्वविधिसन्दर्भात् एव प्रश्नं करोति परिष्कारः क्षम्यतां परियुक्तकारः शुद्धं निष्पन्नरूपं किं भवति पश्यामः चेत् समीचीनम् उत्तरं भवति तृतीयविकल्पः परिष्कारः इति तत्र मूर्धन्यशस्य आगमनं भवति दन्त्यशस्य आगमनम् अशुद्धं पुनश्च तालव्यशस्यपि आगमनमपि अशुद्धं भवति शुद्धमत्र पश्यामः चेत् शुद्धम् उत्तरं किं भवति मूर्धन्यशस्य आगमनमेव शुद्धं भवति अतः परियुक्तकारः परिष्कारः इति शुद्धं भवति तथैव एतत् सर्वं किञ्चित् स्मरणे स्थापयन्तु बहुवारं परीक्षासु आगच्छति एव एतादृशः प्रश्नः एव कदाचित् तत्रापि परिमध्ये विसर्गस्य लोपः अपि जातः अस्तु परवर्ती प्रश्नं प्रति गच्छामः दधियुक्त आनय सन्धिनिष्पन्नरूपं किं भवति अत्र प्रश्नं करोतु दधियुक्त आनय अत्र सन्धिनिष्पन्नरूपं किम् अस्ति दधि आनय दध्यानय दधिनय दधिदानय पश्यामः चेत् समीचीनम् उत्तरम् अत्र भवति दधियुक्त आनय दध्यानय इति इकुयणाचि सूत्रानुसारं यणसन्धि नियमानुसारमेव परिवर्तनं भवति नाम अत्र भवन्तः वक्तुं शक्नुवन्ति एव इकारस्थाने यकारस्य आदेशः भवति दधि अत्र इकार अस्ति इकारस्य किं भवति लोपः भवति यणसन्धि अनुसारम् इकारस्य स्थाने यवर्णस्य आगमनं भवति अतः दधि दधि इत्यत्र भवन्तः इकारस्य लोपः जातः
अनन्तरं कस्य आगमनं भवति द ध हलन्त युक्त य युक्त आ पुनश्च न य एतावत् अस्ति किल। योजयन्तु एव दध्या नय शुद्धम् उत्तरम् अत्र किं भवति दध्यानयति। यण् सन्धिसूत्रानुसारं दध्यानयति नामरूपं शुद्धं भवति। यण् सन्धेः परिभाषा भवति इको यणाचि इति। कदाचित् प्रश्नः भवितुम् अर्हन्ति। परवर्ती प्रश्नः अस्ति पदच्छेदः क्रियते। पदच्छेदः कुत्र भवति इति प्रश्नं करोति। सूत्रे वार्तिके भाष्ये व्याख्याने। पश्यामः चेत् समीचीनम् उत्तरं भवति सूत्रे। पदच्छेदः कुत्र अधिकाधिकः भवति सूत्रे एव अधिकाधिकः पदस्य परिच्छेदः भवति एव। परवर्ती शुद्ध अशुद्धि सन्दर्भात् अस्ति एव क्षम्यतां विशेष्य विशेषणतः एव। शुद्ध अशुद्धि तु वक्तुं शक्नुमः किन्तु तत्र मूलभावं किम् अस्ति विशेष्य विशेषणविषये प्रश्नं करोति एव। विशेष्य विशेषणसन्दर्भात् एव प्रश्नः अस्ति एव। जननी पूज्यास्पदा जननी पूज्यास्पदम् अथवा जननी पूज्यास्पदा जननी पूज्यास्पदा। समीचीनम् उत्तरम् अत्र किं भवति भवन्तः वक्तुम् अर्हन्ति एव। विशेष्य विशेषणसन्दर्भात् एव प्रश्नः अस्ति। जननी अत्र सम्यक् विकल्पं यदि पश्यामः चेत् जननी पूजास्पदा इति एव सम्यक् उत्तरं भवति एव। नैकाः अपि पूज्यास्पदा इति लिखन्ति किन्तु पूज्यास्पदा अशुद्धं भवति, शुद्धं भवति पूजास्पदा इति। पूजयाः युक्ता पूजास्पदा इत्युक्ते पूजयाः युक्ता। परवर्ती प्रश्नं प्रति गच्छामः। रामयुक्त इन शुद्धं निष्पन्नरूपं किम् अस्ति। रामयुक्त इन शुद्धं निष्पन्नरूपं किं भवति। रामेण रामेण रामन रामयुक्त इन रामेण। पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति रामयुक्त इन शुद्धं रूपम् अत्र किं भवति रामेण इति रूपमेव शुद्धं भवति। रामयुक्त इन रामेण इति रूपमेव शुद्धं भवति एव। परवर्ती समय परवर्ती प्रश्नं प्रति गच्छामः। पाचक स्त्री प्रत्यये रूपं भवति। पाचक एतस्य स्त्री रूपं किं भवति इति प्रश्नं करोति। पाचकाः पाचकं पाचिका पाचिकाः। पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति पाचिका इति। पाचक इत्यस्य नाम शुद्धरूपं किं भवति स्त्रीलिङ्गे पाचिका इति भवति। यथा गायकस्य गायिका लेखक लेखिका नायक नायिका तथैव पाचक पाचिका। अत्र पाचकः अस्ति चेत् कदाचित् अन्यत्रापि नाम गायकः भवितुम् अर्हति लेखकः भवितुम् अर्हति। अतः सर्वं स्मरणे स्थापनीयं। यथा पाचक पाचिका तथैव लेखकस्य लेखिका गायकस्य गायिका नायकस्य नायिका तद्वदेव भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। सम्प्रति प्रश्नः भवति एव धातुरूपसन्दर्भात् एव। अत्र प्रश्नं पृच्छति आगम ल्यूट् आगम ल्यूट् अत्र प्रथमपुरुष एकवचने किं रूपं भवति। आगम ल्यूट् अत्र प्रथमपुरुष एकवचने किं रूपं शुद्धं भवति। आगच्छति आगच्छेत् आगच्छत् आगमिष्यति। पश्यामः चेत् समीचीनम् उत्तरम् अत्र भवति आगम युक्त लुट् अत्र सम्यक् उत्तरं भवति आगमिष्यति। लुटि इत्युक्ते अत्र भविष्यत्कालमेव बोधयति एव। लट् लकारस्य लट् इत्युक्ते वर्तमाने लट् लङ् इत्यत्र अतीते लङ् लुट् इत्यत्र भविष्ये लुट् तथैव विधिलिङ् इत्यत्र संभावना मध्ये उचित संभावना मध्ये लोट् इत्यत्र आदेशः। लोट् इत्यत्र आदेशः भवति स्मरणे स्थापयन्तु। लट् इत्यत्र वर्तमाने लङ् इत्यत्र अतीते लुट् इत्यत्र भविष्यते विधिलिङ् क्षम्यतां वि पुनश्च लिङ् विधिलिङ् इत्यत्र उचित अथवा संभावना क्षेत्रे प्रयोगः भवति एव। अथवा लुटि इत्युक्ते लुट् लकार भविष्यत्काले प्रथमपुरुष एकवचने किं रूपं शुद्धम् अत्र चेत् आगमिष्यति रूपमेव शुद्धं भवति। आगमिष्यति एव रूपं शुद्धं भवति एव। लट् लकारः भवति आगच्छति अतः शुद्धमस्ति। आगच्छेत् आगच्छत् आगच्छतु न आगच्छति इति भवति। आगच्छत् भवति चेत् लङ् लकारः भवितुम् अर्हति। अतः अयमपि अशुद्धं भवति अयमपि अशुद्धं भवति। सम्यक् उत्तरम् अत्र आगमिष्यति इति एव सम्यक् उत्तरमेव भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। शुद्धवाक्यं चिनोतु। सम्प्रति एषः प्रश्नः विशेष्य विशेषणात् एव अस्ति एव। माता पूज्या मातरः पूज्या माता पूज्या मातरः पूज्यः। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एव माता पूज्या। समीचीनम् उत्तरम् अत्र किं भवति माता पूज्य एव समीचीनम् उत्तरं भवति एव। यथा माता पूज्याः एकवचने अस्ति बहुवचने अस्ति अतः शुद्धं भवति।
मातरः पूज्या इति अस्ति लिखितम् अस्ति। अत्र एतद् एकवचने अस्ति, किन्तु एतद् क्षम्यताम्, एतद् बहुवचने अस्ति, एतद् एकवचने अस्ति, अतः एतदपि अशुद्धं भवति। मातरः पूज्यः, पूज्यः, अत्र एतत् बहुवचने अस्ति, किन्तु पूज्यः इति शुद्धं न भवति, अतः अयमपि अशुद्धं भवति। अतः शुद्धं भवति एव माता पूज्या इति। तथैव पिता पूज्या अपि भवितुम् अर्हति। बहुवचने किं भवितुम् अर्हति? मातरः पूज्याः इति। मातरः पूज्या इति बहुवचने शुद्धं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। क्रियान्वयी किं? क्रियान्वयी किं? पश्यामः चेत् सम्यक् उत्तरं भवति क्रियान्वयी कारकं। क्रियान्वयी कः अस्ति? क्रियान्वयी कारकम् एव शुद्धं भवति। परवर्ती प्रश्नं प्रति गच्छामः। कस्मिंश्चित् सन्धिविच्छेदे, कस्मिंश्चित् सन्धिविच्छेदं करोतु। कस्मिन् जुक्तचित्, कस्मात् जुक्तचित्, कः जुक्तचित्, कयोः जुक्तचित्। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति कस्मिन् जुक्तचित्। अत्र शुद्धं विकल्पं किं भवति? कस्मिन् जुक्तचित् कस्मिंश्चित् इति शुद्धं भवति। कस्मिन् जुक्तचित् कस्मिंश्चित् इति शुद्धं भवति। कस्मात् जुक्तचित् अत्र कार्यं कुर्मः चेत् किं भवति? कस्माद् चित् इति शुद्धं भवति एव। अतः अयं विकल्पः कश्चित् इति भवति। द्वितीये पश्यामः चेत् कश्चित् इति भवति, तथैव कयोश्चित् इति भवति। अत्र कयोश्चित् इति शुद्धं भवति। अतः सम्यक् विकल्पं पश्यामः चेत् अत्र किं शुद्धम् अस्ति नाम अत्र सम्यक् विकल्पः भवति कस्मिंश्चित्, कस्मिन् जुक्तचित् कस्मिंश्चित् इति शुद्धं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। मुखं भाषणं डेस् प्रमाणं। प्रश्नं करोति मुखं भाषणं डेस् प्रमाणं? विद्या, ध्वनि, शब्द, अर्थ। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एव मुखं भाषणं विद्या प्रमाणम् इति। मुखं भाषणं कः प्रमाणं? विद्या प्रमाणं। चाणक्यस्य उक्तिः भवति मुखं भाषणं किं प्रमाणं? मुखं भाषणं विद्या प्रमाणं। कस्य उक्तिः अस्ति? चाणक्यस्य एव उक्तिः अस्ति एव एतत्। परवर्ती प्रश्नं प्रति गच्छामः। सम्प्रति कारकसन्दर्भात् प्रश्नः अस्ति। पित्रा सह पुत्रः गच्छति इत्यत्र रेखाङ्कितपदस्य सकारणविभक्तिं चिन्वतु। पित्रा सह पुत्रः गच्छति इत्यत्र रेखाङ्कितपदस्य सकारणविभक्तिं चिन्वतु। करणे तृतीया, हेतु तृतीया, अपवर्गे तृतीया, सहार्थे तृतीया। समीचीनम् उत्तरं किं भवितुम् अर्हति? भवन्तः वक्तुं शक्नुवन्ति एव। एतेषु सम्यक् उत्तरं किं भवति? पित्रा सह पुत्रः गच्छति इत्यत्र रेखाङ्कितः किम् अस्ति? सः इति अस्ति। सर्वदा अवगच्छन्तु, सः इति यदि पदम् आगच्छति तत्र सर्वदा किं भवेत्? तृतीया विभक्ति भवेत्। तृतीया नाम यतोहि सः अस्ति अतः सहार्थे तृतीया, अतः सम्यक् विकल्पः अत्र किं भवितुम् अर्हति? सहार्थे तृतीया इति। पित्रा सह पुत्रः गच्छति अतः पित्रा सह पुत्रः अस्ति, अत्र सम्यक् विकल्पः भवति सहार्थे तृतीया इति। परवर्ती प्रश्नं प्रति गच्छामः। 26तमः प्रश्नः भवति। परवर्ती प्रश्नं भवति राजेव सन्धिविच्छेदम्। अत्र पुनश्च सन्धिविच्छेदसन्दर्भात् प्रश्नः आगच्छति। राजेव अत्र सन्धिविच्छेदं किं भवति? राजन्युक्त इव, राजायुक्त इव, राज्ञायुक्त इव, राज्ञीयुक्त इव। प्रश्नः गुणसन्धिसन्दर्भात् भवति एव। गुणसन्धिमध्ये सूत्रं किम् अस्ति? अदेङ् गुणः इति तत्र शुद्धं नाम सूत्रं भवति अदेङ् गुणः। अस्तु, सूत्रमपि स्मरणे स्थापयन्तु। अत्र प्रश्नं करोति राजेव, अत्र सन्धिविच्छेदं किं भवति? पश्यामः चेत् अत्र सन्धिविच्छेदं सम्यक् उत्तरं भवति राजायुक्त इव राजेव। यथा राजायुक्त इव अस्ति तथैव गणयुक्त ईश गणेशः, तथैव इतोपि भवितुम् अर्हन्ति यथा गणेश उपेन्द्र, उपयुक्त इन्द्र उपेन्द्र, गजेन्द्र, गजयुक्त इन्द्र गजेन्द्र, तद्वदेव तथैव महेन्द्र अपि भवितुम् अर्हति, यथेष्टम् अपि भवितुम् अर्हति, यथायुक्त इष्टं यथेष्टम्। अतः एतत् सर्वं स्मरणे स्थापयन्तु, किन्तु परिभाषामपि स्थापयन्तु। अत्र सूत्रं भवति अदेङ् गुणः इति। अदेङ् गुणसूत्रानुसारम् अत्र किं भवति? अवर्णादिपरे यदि अन्यपूर्वपरयोः रेफो गुण आदेशः भवति एव। इत्युक्ते अ अथवा आ अनन्तरं यदि हर्षि इकार आगच्छति चेत् तत्र एकारस्य आदेशः भवति। परवर्ती प्रश्नं प्रति गच्छामः। 27 प्रश्नः अस्ति। दशरथस्य कति पत्न्यः आसन्? प्रश्नः अत्र अस्ति दशरथस्य कति पत्न्यः आसन्? 3, 3, 3, 3। पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति दशरथस्य 3 पत्न्यः आसन्। यथा किं भवति? 3 इति रूपं कथं चलति एकवारम् अवगच्छन्तु। पुल्लिङ्गे 3 इति भवति, अत्र 3 इति यत्र कुत्र भवति? पुल्लिङ्गे भवति। 3 इति स्त्रीलिङ्गे भवति, ज्ञातवन्तः एव, 3स्य प्रयोगः स्त्रीलिङ्गे भवति। 3 इत्यस्य नपुंसकलिङ्गे भवति। 3 तु नास्ति एव, अत्र 3 इति मूलरूपं कदाचित् भवितुम् अर्हति। अत्र सम्यक् उत्तरं भवति पुल्लिङ्गे 3, स्त्रीलिङ्गे 3, नपुंसकलिङ्गे 3। अतः सम्यक् उत्तरम् अत्र भवति 3 इति। सम्यक् उत्तरं किं भवति? अत्र 3 इति एव सम्यक् उत्तरं भवति। दशरथस्य कति पत्न्यः आसन्? 3 पत्न्यः आसन् एव। परवर्ती प्रश्नं प्रति गच्छामः।
पति शब्दस्य तृतीय एकवचने शब्दरूपसन्दर्भात् एव प्रश्नः अस्ति। पति शब्दस्य तृतीय एकवचने किं रूपं शुद्धं भवति? पतिना, पत्या, पत्ये, पत्युः। पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति। पतिशब्दस्य तृतीय एकवचने किं रूपं शुद्धं भवति इत्युक्ते अत्र पतिशब्दस्य तृतीय एकवचने शुद्धं रूपम् अस्ति पत्या इति। यथा मतिशब्दस्य मत्या तथैव पतिशब्दस्य पत्या इति रूपं शुद्धं भवति। पतिशब्दस्य सम्यक् उत्तरं यथा मति, गति तथैव अत्र पति अपि भवति एव। परवर्ती प्रश्नं पश्यन्तु। पठयुक्तशत्रु पुनश्च प्रत्ययसन्दर्भात् एव प्रश्नः अस्ति। पठयुक्तशत्रु किं सम्यक् भवितुमर्हति? पठत्, पठमानः, पठनं, पठितवान्। पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति पठयुक्तशत्रु पठत् इति रूपं शुद्धं भवति। शत्रुप्रत्ययान्त प्रत्ययस्य अपि रूपत्रिविधं भवति। यथा पुल्लिङ्गे पठतः इति भवति। क्षम्यतां पुल्लिङ्गे पठन् इति रूपं शुद्धं, स्त्रीलिङ्गे पठन्ति इति रूपं शुद्धं, नपुंसकलिङ्गे पठत् इति रूपं शुद्धं भवति एव। अतः पश्यामः चेत् अत्र शुद्धम् उत्तरं किं भवति? शत्रुप्रत्ययान्तशब्दः कः अस्ति अत्र? पठत् इति सम्यक् भवति। पठमानः कदाचित् आत्मनेपदे भवति चेत् तत्र सानच् प्रत्ययः अत्र भवितुमर्हति। सानच् प्रत्ययस्य नाम विकल्पः भवति एव, अतः सानच् भवितुमर्हति। तथैव पठनम् अत्र ल्यूट् प्रत्ययः भवितुमर्हति। तद्वदेव पठितवान् तबुतु प्रत्ययः भवितुम् अर्हति एव। तथैव अत्रापि तबुतु प्रत्ययः इति भवितुमेव अर्हति एव। अस्तु, सम्प्रति अग्रे परवर्ती प्रश्नं प्रति गच्छामः। अत्र शत्रुप्रत्ययात् एव प्रश्नः आसीत्। पठयुक्तशत्रु पठत् इति रूपमेव शुद्धं भवति एव। इन्द्रस्य स्त्री अन्तिमप्रश्नः अस्ति। इन्द्रस्य स्त्री का? इन्द्रस्य स्त्री इन्द्री, इन्द्रिं, सचि, इन्द्राणि। पश्यामः चेत् तत्र सम्यक् उत्तरं भवति एव। इन्द्रस्य स्त्री इन्द्राणि एव शुद्धम् उत्तरं भवति। धन्यवादः मित्राणि। अद्य वयं चर्चां कृतवन्तः एव। प्रायः 30 एव प्रश्नाः सन्ति आसन् एव, यत्र वयं चर्चां कृतवन्तः व्याकरणसन्दर्भे, यत्र सन्धिसन्दर्भात्, प्रकृतिप्रत्ययसन्दर्भात्, पुनश्च कारकसन्दर्भात्, परिभाषाप्रकरणसन्दर्भात्, समासं केवलं विहाय अन्य सर्वेषु विषयेषु वयं चर्चां कृतवन्तः। मिलामः मित्राणि पुनश्च आगामि सत्रे। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि, नमस्कारः।